ॐ श्री गुरुभ्यो नमः। हरिः ॐ। अथ श्रीललिता त्रिशती स्तोत्रम्। ध्यानम् अतिमधुरचापहस्तामपरिमितामोदबाणसौभाग्याम् अरुणामतिशयकरुणामभिनवकुलसुन्दरी वन्दे। हयग्रीव उवाच इत्येवन्ते मया ख्यातम् देव्या नाम शतत्रयम् रहस्यातिरहस्यत्वाद् गोपनीयम् त्वया मुने। शिववर्णानि नामानि श्रीदेव्या कथितानि हि शक्त्यक्षराणि नामानि कामेश कथितानि च उभयाक्षरनामानि ह्युभाभ्यां कथितानि वै तदन्यैर्ग्रथितं स्तोत्रम् एतस्य सदृशं किमु ज्ञानेन सदृशं स्तोत्रम् श्रीदेवी प्रीतिदायकम् लोकत्रयेऽपि कल्याणम् सम्भवेन्नात्र संशयः। सूत उवाच इति हयमुखगीतं स्तोत्रराजन्निशम्य प्रगलितकलुषो भूचित्तपर्याप्तिमेत्य निजगुरुमथनत्वा कुम्भजन्मा तदुक्तं पुनरधिकरहस्यं ज्ञातुमेवं जगाद। अगस्त्य उवाच अश्वानन महाभाग रहस्यमपि मे वद शिववर्णानि कान्यत्र शक्तिवर्णानि कानि हि उभयोरपि वर्णानि कानि वा वद देशिक इति पृष्टः कुम्भजेन। हयग्रीवो वदत् पुनः। हयग्रीव उवाच तव गोप्यं किमस्तीह साक्षादम्बानुशासनात् इदं त्वतिरहस्यन्ते वक्ष्यामि शृणु कुम्भज। एतद्विज्ञानमात्रेण श्रीविद्या सिद्धिदा भवेत् कत्रयं हद्वयं चैव शैवो भागः प्रकीर्तितः शक्त्यक्षराणि शेषानि ह्रीङ्कार उभयात्मकः एवौ विभागमज्ञात्वा ये विद्या जपशालिनः न तेषां सिद्धिदा विद्या कल्पकोटिशतैरपि चतुर्भिः शिवचक्रैश्च शक्तिचक्रैश्च पञ्चभिः नवचक्रैश्च संसिद्धं श्रीचक्रं शिवयोर्वपुः त्रिकोणमष्टकोणञ्च दशकोणद्वयं तथा चतुर्दशारञ्चैतानि शक्तिचक्राणि पञ्च च बिन्दुश्चाष्टदलं पद्मं पद्मं षोडशपत्रकम् चतुरश्रं च चत्वारि शिवचक्राण्यनुक्रमात् त्रिकोणे बैन्दवं श्लिष्टम् अष्टारेष्टदलाम्बुजम् दशारयो षोडशारं भूगृहं भुवनाश्रके शैवानामपि शाक्तानां चक्राणां च परस्परम् अविनाभावसम्बन्धं यो जानाति स चक्रवित् त्रिकोणरूपिणी शक्तिर्बिन्दुरूपपरः शिवः अविनाभावसम्बन्धं तस्मात् बिन्दुत्रिकोणयोः एवौ विभागमज्ञात्वा श्रीचक्रय्यः समर्चयेत् न तत्फलमवाप्नोति ललिताम्बा न तुष्यति ये च जानन्ति लोकेऽस्मिन् श्रीविद्याचक्रवर्तिनीम्
चक्रवेदिनः सामान्यवेदिनः सर्वे विशेषज्ञोऽति दुर्लभः स्वयं विद्या विशेषज्ञः विशेषज्ञं समर्चयेत् तस्मै देयं ततो ग्राह्यम् अशक्तस्तस्य दापयेत् अन्धन्तमः प्रविशन्ति ये विद्यां समुपासते इति श्रुतिरपाहैतान् विद्योपासकान् पुनः विद्यान् योपासकानेव निन्दत्यारुणिकी श्रुतिः अश्रुतासश्रुतासश्च यज्जानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकता इव संयन्ति रश्मिभिः समुदीरिताः अस्माल्लोकादमुष्माच्चेत्याह चारण्यकः श्रुतिः यस्य नो पश्चिमं जन्म यदि वा शङ्करः स्वयं तेनैव लभ्यते विद्या श्रीमत्पञ्चदशाक्षरी इति मन्त्रेषु बहुधा विद्याया महिमोच्यते मोक्षैकहेतुविद्या तु श्रीविद्या नात्र संशयः न शिल्पादिज्ञानयुक्ते विद्वच्छब्दः प्रयुज्यते मोक्षैकहेतुविद्या सा श्रीविद्यैव न संशयः तस्माद्विद्याविदेवात्र विद्वान् विद्वानितीर्यते स्वयं विद्याविदेदद्याख्यापयेतद्गुणान् सुधीः स्वयं विद्यारहस्यज्ञः विद्यामाहात्म्यवेद्यपि विद्याविदन्नार्चयेच्चेत् को वा तं पूजयेज्जनः प्रसङ्गादिदमुक्तन्ते प्रकृतं शृणु कुम्भज यः कीर्तयेत् सकृद्भक्त्या दिव्यनामशतत्रयं तस्य पुण्यमहो वक्ष्ये शृणु त्वं कुम्भसम्भव रहस्यनाम साहस्रपाठे यत्फलमीरितं तत्फलं कोटिगुणितम् एकनाम जपाद्भवेत् कामेश्वरी कामेशाभ्यां कृतन्नाम शतत्रयं नान्येन तुलयेदेतत् स्तोत्रेणान्यकृतेन च श्रियः परम्परायस्य भाविवाच्चोत्तरोत्तरं तेनैव लभ्यते चैतत् पश्चाच्छ्रेयः परीक्षयेत् अस्या नाम्नां त्रिशत्यास्तु महिमा केन वर्ण्यते या स्वयं शिवयोर्वक्त्रपद्माभ्यां परिनिःसृता नित्यं षोडशसङ्ख्याकान् विप्रानादौ तु भोजयेत् अभ्यक्तां स्थिलतैलेन स्नातानुष्णेन वारिणा अभ्यर्च्य गन्धपुष्पाद्यैः कामेश्वर्यादिनामभिः सूपापूपैः शर्कराद्यैः पायसैः फलसंयुतैः विद्याविदो विशेषेण भोजयेत् षोडशद्विजान् एवं नित्यार्चनं कुर्यादादौ ब्राह्मणभोजनम् त्रिशतीनामभिः पश्चात् ब्राह्मणान् क्रमशोर्चयेत् तैलाभ्यङ्गादिकं दत्त्वा विभवे सति भक्ति ततः शुक्लप्रतिपदारभ्य पौर्णमास्यवधिक्रमात् दिवसे दिवसे विप्रा भोज्या 20 संख्यया दशभिः पञ्चभिर्वापि त्रिभिरेकेन वादिनैः 63 षष्टिशतौ विप्राः
सम्भोज्यास्त्रिशतङ्क्रमात् एवै यः कुरुते भक्त्या जन्म मध्ये सकृन्नरः तस्यैव सफलं जन्म मुक्तिस्तस्य करे स्थिरा रहस्य नाम साहस्रभोजनेऽप्येवमेव हि आदौ नित्यबलिं कुर्यात् पश्चात् ब्राह्मणभोजनम् रहस्य नाम साहस्रमहिमा यो मयोदितः शशीकरानुरत्रैकनाम्नो महिमवारिधेः वाग्देवी रचिते नाम साहस्ने यद्यदीरितम् तत्फलं कोटिगुणितं नाम्नोऽप्येकस्य कीर्तनात् एतदन्यैर्जपैः स्तोत्रैरर्चनैर्यत्फलं भवेत् तत्फलं कोटिगुणितं भवेन्नाम शतत्रयात् वाग्देवी रचिते स्तोत्रे तादृशो महिमा यदि साक्षात् कामेश कामेशी कृतेऽस्मिन् गृह्यतामिति सकृत् संकीर्तनादेव नाम्नाम्नस्मिन् शतत्रये भवेत् चित्तस्य पर्याप्तिर्न्यूनमन्यानपेक्षिणी न ज्ञातव्यमितोऽप्यन्यन् न जप्तव्यं च कुम्भज यद्यत् साध्यतमं कार्यं तत्तदर्थमिदं जपेत् तत्तत्फलमवाप्नोति पश्चात् कार्यं परीक्षयेत् ये ये प्रयोगास्तन्त्रेषु तैस्तैर्यत् साध्यते फलं तत्सर्वं सिद्ध्यति क्षिप्रं नाम त्रिशतकीर्तनात् आयुष्करं पुष्टिकरं पुत्रदौ वश्यकारकं विद्याप्रदं कीर्तिकरं सुखवित्वप्रदायकं सर्वसम्पत्प्रदं सर्वभोगदं सर्वसौख्यदं सर्वाभीष्टप्रदं चैव देव्यानाम शतत्रयम् एतज्जपपरो भूयान्नान्यदिच्छेत् कदाचन एतत्कीर्तनसन्तुष्टा श्रीदेवी ललिताम्बिका भक्तस्य यद्यदिष्टं स्यात् तत्तत्पूरयते ध्रुवम् तस्मात् कुम्भोद्भवमुने कीर्तयत्वमिदं सदा नापरं किञ्चिदपि ते बोधव्यमवशिष्यते इति ते कथितं स्तोत्रं ललिता प्रीतिदायकम् नाविद्या वेदिने ब्रूयान्ना भक्ताय कदाचन न शठाय न दुष्टाय नाविश्वासाय कर्हिचित् यो ब्रूयात् त्रिंशतीं नाम्नां तस्यानर्थो महान् भवेत् इत्याज्ञा शाङ्करी प्रोक्ता तस्माद् गोप्यमिदं त्वया ललिता प्रेरितेनैव मयोक्तं स्तोत्रमुत्तमम् रहस्य नाम साहस्रादपि गोप्यमिदं मुने सूत उवाच एवमुक्त्वा हयग्रीवः कुम्भजन्तापसोत्तमम् स्तोत्रेणानेन ललितां स्तुत्वा त्रिपुरसुन्दरीम् आनन्दलहरीमग्नमानसः समवर्तत इति श्रीब्रह्माण्डपुराणे उत्तराखण्डे श्रीहयग्रीवागस्त्य संवादे श्रीललितात्रिशती स्तोत्रकथनं सम्पूर्णम्। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अथ ध्यानम् अतिमधुरचापहस्तामपरिमितामोद बाणसौभाग्याम् अरुणामतिशयकरुणामभिनवकुलसुन्दरी वन्दे।
अथ श्रीललिता त्रिशतीस्तोत्रम् हयग्रीव उवाच इत्येवं ते मया ख्यातं देव्या नामशतत्रयं रहस्यातिरहस्यात् त्वाद्गोपनीयं त्वया मुने शिववर्णानि नामानि श्रीदेव्या कथितानि शक्तयक्षराणि नामानि कामेश कथितानि च उभयाक्षरनामानि युभाभ्यां कथितानि वै तदनैर्ग्रथितं स्तोत्रम् एतस्य सदृशं किमो नानेन सदृशं स्तोत्रम् श्रीदेवी प्रीतिदायकं लोकत्रयेऽपि कल्याणं सम्भवेनात्र संशयः सूत उवाच इति हयमुखगीतं स्तोत्रराजन् निशम्य इति हयमुखगीतं स्तोत्रराजन्निशम्य प्रगलितकलुषो भूचित्तपर्याप्तिमेत्य निजगुरुमदनत्वा कुम्भजन्मातदुक्तं पुनरधिकरहस्यं ज्ञातुमेवं जगाद अगस्त्य उवाच अश्वानन महाभागा रहस्यमपि मे वद शिववर्णानि कान्यत्र शक्तिवर्णानि कानि उभयोरपि वर्णानि कानि वा वद देशिका इति पृष्ठः कुम्भजेन हयग्रीवो वदत् पुनः हयग्रीव उवाच तव गोप्यन् किमस्तीह साक्षादां भानुशासनात् इदं त्वति रहस्यन्ते वक्ष्यामि शृणु कुम्भज एतद्विज्ञानमात्रेण श्रीविद्या सिद्धिदा भवेत् क्रतयं हद्वयं चैव शैवो भागः प्रकीर्तितः शक्त्यक्षराणि शेषाणि ह्रीङ्कार उभयात्मकः एवौ विभागमज्ञात्वा ये विद्या जपशालिनः न तेषां सिद्धिदा विद्या कल्पकोटिशतैरपि चतुर्भिः शिवचक्रैश्च शक्तिचक्रैश्च पञ्चभिः नवचक्रैश्च संसिद्धं श्रीचक्रं शिवयोर्वपुः त्रिकोणमष्टकोणं च दशकोणद्वयं तथा चतुर्दशारञ्चैतानि शक्तिचक्राणि पञ्च च बिन्दुश्चाष्टदलं पद्मं षोडशपत्रकं चतुरस्रं च चत्वारि शिवचक्राण्यनुक्रमात् त्रिकोणे पैन्दवं श्लिष्टम् अष्टारेष्टदलाम्बुजं दशारयोः षोडशारं भृगुहं भुवनाश्रके शैवानामपि शाक्तानां चक्राणां च परस्परम् अविनाभावसम्बन्धं यो जानाति स चक्रवित् त्रिकोणरूपिणी शक्तिर्बिन्दुरूप परः शिवः
अविनाभावसम्बन्धं तस्माद्बिन्दुत्रिकोणयोः एवौ विभागमज्ञात्वा श्रीचक्रय्यः समर्चयेत् न तत्फलमवाप्नोति ललिताम्बानुतुष्यति ये च जानन्ति लोकेऽस्मिन् श्रीविद्याचक्रवेदिनः सामान्यवेदिनः सर्वे विशेषज्ञोऽतिदुर्लभः स्वयं विद्याविशेषज्ञः विशेषज्ञं समर्चयेत् तस्मै देयं ततो ग्राह्यम् अशक्तस्तस्य दापयेत् अन्धन्थमः प्रविशन्ति ये विद्यां समुपासते इति श्रुतिरपाहैतानविद्योपासकान् पुनः विद्यान्योपासकानेन निन्द्यत्यारुणिकी श्रुतिः अश्रुता सश्च यच्छानो येऽप्ययुज्वनः सर्वन्त्यो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकता इव संयन्ते रश्मिभिः समुदीरिता अस्माल्लोकादमुष्माच्चे याः चारण्यकः श्रुतिः यस्य नो पश्चिमं जन्म यदि वा शङ्करः स्वयं तेनैव लभ्यते विद्या श्रीमत्पञ्चदशाक्षरी इति मन्त्रेषु बहुधा विद्याया महिमोच्यते मोक्षैकहेतुविद्या तु श्रीविद्या नात्र संशयः न शिल्पादिज्ञानयुक्ते विद्वच्छब्दः प्रयुज्यते मोक्षैकहेतुविद्या सा श्रीविद्यैव न संशयः तस्माद्विद्याविदेवात्र विद्वान्निटीर्यते स्वयं विद्याविदेदध्याख्याप्ययेत्थ गुणां सुधीः स्वयं विद्यारहस्यघ्नः विद्यामाहात्म्यवेद्यपि विद्याविदन्नार्चये चेत् को वा तं पूजयेज्जनः प्रसङ्गादिदमुक्तं ते प्रकृतं शृणु कुम्भज यः कीर्तयेत् सत्कृद्भक्त्या दिव्यानामशतत्रयं तस्य पुण्यमहौ वक्ष्ये शृणुत्वं कुम्भसम्भव रहस्य नाम सहस्रपाठे यत्फलमीरितं तत्फलं कोटिगुणितमेकनाम जपाद्भवेत् कामेश्वरी कामेशाभ्यां कृतं शतत्रयं नान्येन तुलयेदेतत् स्तोत्रेणान्यकृतेन च श्रेयः परम्परा यस्य भावि वा चोत्तरोत्तरं तेनैव लभ्यते चैतत् पश्चाश्रेयः परीक्षयेत् अस्या नाम्नां त्रिशत्यास्तु महिमा केन वर्ण्यते या स्वयं शिवयोर्वक्त्रा पद्माभ्यां परिनिसृता
नित्यं षोडशसङ्ख्याकान् विप्रानादौ तु भोजयेत् अभ्यक्तां तैलेन स्नातानुष्ठेन वारिणा अभ्यर्च गन्धपुष्पाद्यैः कामेश्वर्यादिनामभिः सूपापूपैः शर्कराज्यैः पायसैः फलसंयुतैः विद्याविदो विशेषेण भोजयेत् षोडशद्विजान् एवं नित्यार्चनं कुर्यादादौ ब्राह्मणभोजनं त्रिशतीनामभिः पश्चात् ब्राह्मणाक्रमशोचयेत् तैलाभ्यङ्गादिकं दत्त्वा विभवे सति भक्तितः शुक्लप्रतिपदारभ्य पौर्णमास्यवधिक्रमात् दिवसे दिवसे विप्रा भोजा विंशतिसङ्ख्यया दशभिः पञ्चभिर्वापि त्रिभिरेकनवादिनैः त्रिशतौ विप्राः सम्भोज्यास्त्रिशतं क्रमात् एवैह्यकुरते भक्त्या जन्म मध्ये सुकुन्नरः तस्यैव सफलं जन्म मुक्ति तस्य करे स्थिरा रहस्य नाम सहस्रभोजने प्येवमेव हि अदौ नित्यबलिं कुर्यात् पश्चात् ब्राह्मणभोजनं रहस्य नाम सहस्रमहिमायो मयोदितः शशीकरानुरत्रैकनाम्नो महिमवारिधेः वाग्देवी रचिते नाम सहस्ने यद्यदीरितं तत्फलं कोटिगुणितं नाम्नोऽप्येकस्य कीर्तनात् एतद्धनैर्जपैस्तोत्रैरर्चनैर्यत्तत्फलं भवेत् तत्फलं कोटिगुणितं भवन्नेनाम शतत्रयात् वाग्देवी रचिते स्तोत्रे तादृशो महिमा यदि साक्षात् कामेश कामेशे कृतेऽस्मिन् गृह्यतामिति सकृत् संकर्तनादेव नाम्नानस्मिन् शतत्रये भवच्चित्तस्य पर्याप्ते न्यूनं मन्यानपेक्षिणे न ज्ञातव्यमितोऽप्यन्यन् न जपन् त्वञ्च कुम्भजा यद्यसाध्यतमं कार्यं तत्तदर्थमिदं जपे तत्फलमवाप्नोति पश्चात् कार्यं परीक्षयेत् ये ये प्रयोगास्तन्त्रेषु तैस्थैर्यस्याध्यते फलं तत्सर्वं सिद्ध्यते क्षिप्रं नाम त्रिशतकीर्तनात् आयुष्करं पुष्टकरं पुत्रदौ वश्यकारकं विद्याप्रदं कीर्तिकरं सुखविद्वप्रदायकं सर्वसम्पत्प्रदं
सर्वभोगदं सर्वसौख्यदं सर्वाभीष्टप्रदं चैव देव्यानामशतत्रयम् एतज्जपपरो भूयान् नान्यदिच्छेत् कदाचन एतत् कीर्तन सन्तुष्टा श्रीदेवी ललिताम्बिका भक्तस्य यद्यदिष्टं स्यात् तत्तत्पूरयते ध्रुवम् तस्मात् कुम्भोद्भवमुने कीर्तया त्वमिदं सदा नापरं किञ्चिदपि ते बोधव्यमवशिष्यते इति ते कथितं स्तोत्र ललिता प्रीतिदायकं नाविद्या वेदिने ब्रूयान् न भक्ताय कदाचन न शठाय न दुष्टाय न विश्वासाय कर्हिचित् यो ब्रूयात्रिशतीं नाम्यां तस्यानर्धो महान् भवेत् इतज्ञा शङ्करी प्रोक्ता तस्मात् गोप्यमिदं त्वया ललिता प्रेरितेनैव मयोक्तं स्तोत्रमुत्तमम् रहस्य नाम सहस्रादपि गोप्यमिदं मुने सूत उवाच एवमुक्ता हयग्रीवः कुम्भजं तापसोत्तमम् स्तोत्रेणानेन ललितां स्तुत्वा त्रिपुरसुन्दरीम् आनन्दलहरीमग्नं मनसः समवर्तत इति श्रीब्रह्माण्डपुराणे उत्तराखण्डे श्रीहयग्रीवागस्त्यसंवादे श्रीललिता त्रिशतीस्तोत्रकथनं सम्पूर्णम्। अथ ध्यानम् अतिमधुरचापहस्तामपरिमितामोदबाणसौभाग्याम् अरुणामतिशयकरुणामभिनवकुलसुन्दरी वन्दे। अथ श्रीललिता त्रिशती उत्तरपीठिका। हयग्रीव उवाच इत्येवं ते मया ख्यातं देव्या नाम शतत्रयं रहस्यातिरहस्यत्वाद् गोपनीयं त्वया मुने शिववर्णानि नामानि श्रीदेव्या कथितानि हि शक्त्यक्षराणि नामानि कामेश कथितानि च उभयाक्षरनामानि युभाभ्यां कथितानि वै तदन्यैर्ग्रथितं स्तोत्रम् एतस्य सदृशं किमु नानेन सदृशं स्तोत्रम् श्रीदेवी प्रीतिदायकम् लोकत्रयेऽपि कल्याणम् सम्भवेन्नात्र संशयः। सूत उवाच इति हयमुखगीतं स्तोत्रराजन्निशम्य प्रगलितकलुषो भूचित्तपर्याप्तिमेत्य निजगुरुमथनत्वा कुम्भजन्मातदुक्तं पुनरधिकरहस्यं ज्ञातुमेवं जगाद। अगस्त्य उवाच अश्वानन महाभाग रहस्यमपि मे वद शिववर्णानि कान्यत्र शक्तिवर्णानि कानि हि उभयोरपि वर्णानि कानि वा वद देशिका इति पृष्टः कुम्भजेन
हयग्रीवो वदत् पुनः हयग्रीव उवाच तव गोप्यं किमस्तीह साक्षादम्बानुशासनात् इदं त्वतिरहस्यन्ते वक्ष्यामि शृणु कुम्भज एतद्विज्ञानमात्रेण श्रीविद्या सिद्धिदा भवेत् तत्रयं हद्वयं चैव शैवो भागः प्रकीर्तितः शक्त्यक्षराणि शेषाणि ह्रीङ्कारबुभयात्मकः एवौ विभागमज्ञात्वा ये विद्या जपशालिनः न तेषां सिद्धिदा विद्या कल्पकोटिशतैरपि चतुर्भिः शिवचक्रैश्च शक्तिचक्रैश्च पञ्चभिः नवचक्रैश्च संसिद्धम् श्रीचक्रं शिवयोर्वपुः त्रिकोणमष्टकोणं च दशकोणद्वयं तथा चतुर्दशारं चैतानि शक्तिचक्राणि पञ्च च बिन्दुश्चाष्टदलं पद्मं षोडशपत्रकं चतुरस्रं च चत्वारि शिवचक्राण्यनुक्रमात् त्रिकोणे बैन्दवं श्लिष्टम् अष्टारेष्टदलाम्बुजम् दशारयोः षोडशारं भूगृहं भुवनाश्रके शैवानामपि शाक्तानां चक्राणां च परस्परम् अविनाभावसम्बन्धम् यो जानाति स चक्रवित् त्रिकोणरूपिणी शक्तिर्बिन्दुरूपपरः शिवः अविनाभावसम्बन्धम् तस्मात् बिन्दुत्रिकोणयोः एवौ विभागमज्ञात्वा श्रीचक्रय्यः समर्चयेत् न तत्फलमवाप्नोति ललिताम्बा न तुष्यति ये च जानन्ति लोकेऽस्मिन् श्रीविद्या चक्रवेदिनः सामान्यवेदिनः सर्वे विशेषज्ञोऽति दुर्लभः स्वयं विद्या विशेषज्ञः विशेषज्ञं समर्चयेत् तस्मै देयं ततो ग्राह्यम् असक्तस्तस्य दापयेत् अन्धन्तमः प्रविशन्ति ये विद्यां समुपासते इति श्रुतिरपाहैता न विद्योपासकान् पुनः विद्यान्योपासकानेव निन्दत्यारुणिकी श्रुतिः अश्रुता सश्च यज्जानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकता इव संयन्ति रश्मिभिः समुदीरिताः अस्माल्लोकादमुष्माच्छेत्याह चारण्यकश्रुतिः यस्य नो पश्चिमं जन्म यदि वा शङ्करः स्वयं तेनैव लभ्यते विद्या श्रीमत्पञ्चदशाक्षरी इति मन्त्रेषु बहुधा विद्याया महिमोच्यते मोक्षैकहेतुविद्या तु श्रीविद्या नात्र संशयः न शिल्पादिज्ञानयुक्ते विद्वच्छब्दः प्रयुज्यते मोक्षैकहेतुविद्या सा
श्रीविद्यैव न संशयः तस्माद्विद्या विदेवात्र विद्वान् विद्वानितीर्यते स्वयं विद्या विदेदध्याध्यापयेत्तद्गुणान् सुधीः स्वयं विद्यारहस्यज्ञः वेद्यपि विद्याविदन्नार्चयेच्चेत् को वा तं पूजयेज्जनः प्रसङ्गादिदमुक्तं ते प्रकृतं शृणु कुम्भज यः कीर्तयेत् सकृद्भक्त्या दिव्यनामशतत्रयं तस्य पुण्यमहं वक्ष्ये शृणुत्वं कुम्भसम्भव रहस्य नाम सहस्रपाठे यत्फलमीरितम् तत्फलं कोटिगुणितमेकनाम जपाद्भवेत् तत्फलं कोटिगुणितमेकनाम जपाद्भवेत् कामेश्वरी कामेशाभ्यां कृतन्नाम शतत्रयं नान्येन तुलयेदेतत् श्रोत्रेणान्यकृतेन च श्रियः परम्परायस्य भाविवाचोत्तरोत्तरम् तेनैव लभ्यते चैतत् पश्चाच्छेयः परीक्षयेत् अस्यान्नाम्नां त्रिशत्यास्तु महिमा केन वर्ण्यते या स्वयं शिवयोर्वक्त्र पद्माभ्यां परिनिसृता नित्यं षोडशसाङ्ख्यान् विप्रनादौ तु भोजयेत् अभ्याक्तां स्थिलतैलेन स्नातानुष्णेन वारिणा अभ्यर्चगन्धपुष्पाद्यैः कामेश्वर्यादिनामभिः सूपापूपैः शर्कराद्यैः पायसैः फलसंयुतैः विद्याविदो विशेषेण भोजयेत् षोडशद्विजान् एवं नित्यार्चनं कुर्यादादौ ब्राह्मणभोजनं त्रिशतीनामभिः पश्चात् ब्राह्मणान् क्रमशोर्चयेत् तैलाभ्यङ्गादिकं दत्त्वा विभवे सति भक्तितः शुक्लप्रतिपदारभ्य पौर्णमास्यवधिक्रमात् दिवसे दिवसे विप्रा भोज्या 20 संख्यया दशभिः पञ्चभिर्वापि त्रिभिरेकेन वादिनैः त्रिषष्टिशतौ विप्राः सम्भोज्यास्त्रिशतं क्रमात् ये वै यः कुरुते भक्त्या जन्म मध्ये सकृन्नरः तस्यैव सफलं जन्म मुक्तिस्तस्य करे स्थिरा रहस्य नाम सहस्रभोजनेऽप्यवमेव हि आदौ नित्यबलिं कुर्यात् पश्चात् ब्राह्मणभोजनं रहस्य नाम सहस्रमहिमा यो मयोदितः शशीकराणुरत्रैकनाम्नो महिमवारिधेः वाग्देवी रचिते नाम साहस्ने यद्यदीरितम् तत्फलं कोटिगुणितं नाम्नोऽप्येकस्य कीर्तनात् एतदन्यैर्जपैस्तोत्रैरर्चनैर्यत्फलं भवेत्
तत्फलं कोटिगुणितं भवेन्नाम शतत्रयात् वाग्देवी विरचिते स्तोत्रे तादृशो महिमा यदि साक्षात् कामेश कामेशी कृतेऽस्मिन् गृह्यतामिति सकृत्सङ्कीर्तनादेव नाम्नामस्मिन् शतत्रये भवेच्चित्तस्य पर्याप्तिर्न्यूनमन्यानपेक्षिणी न ज्ञातव्यमितोऽप्यन्यन् न जप्तव्यं च कुम्भज यद्यत् साध्यतमं कार्यं तत्तदर्थमिदं जपेत् तत्तत्फलमवाप्नोति पश्चात् कार्यं परीक्षयेत् ये ये प्रयोगास्तन्त्रेषु तैस्तैर्यत् साध्यते फलम् तत्सर्वं सिद्ध्यति क्षिप्रं नाम त्रिशतकीर्तनात् आयुष्करं पुष्टिकरं पुत्रदौवश्यकारकं विद्याप्रदं कीर्तिकरं सुखवित्वप्रदायकं सर्वसम्पत्प्रदं सर्वभोगदं सर्वसौख्यदं सर्वाभीष्टप्रदं चैव देव्या नाम शतत्रयम् एतज्जपतरो भूयान्यच्छिद् यदिच्छेत् कदाचन नान्यदिच्छेत् कदाचन एतत् कीर्तनसन्तुष्टा श्रीदेवी ललिताम्बिका भक्तस्य यद्यदिष्टं स्यात् तत्पूरयते ध्रुवम् तस्मात् कुम्भोद्भवमुने कीर्तयत्वमिदं सदा नापरं किञ्चिदपि ते बोद्धव्यमवशिष्यते इति ते कथितं स्तोत्रं ललिता प्रीतिदायकं नाविद्या वेदिने ब्रूयान्ना भक्ताय कदाचन न शठाय न दुष्टाय नाविश्वासाय कर्हिचित् यो ब्रूयात् त्रिशतीं नाम्नां तस्यानर्थो महान् भवेत् इत्याज्ञा शाङ्करी प्रोक्ता तस्मात् गोप्यमिदं त्वया ललिता प्रेरितेनैव मयोक्तं स्तोत्रमुत्तमम् रहस्य नाम साहस्रादपि गोप्यमिदं मुने सूत उवाच एवमुक्त्वा हयग्रीवः कुम्भजन्तापसोत्तमम् स्तोत्रेणानेन ललितां स्तुत्वा त्रिपुरसुन्दरीम् आनन्दलहरीमग्नमानसः समवर्तत इति श्रीब्रह्माण्डपुराणे उत्तराखण्डे श्रीहयग्रीवागस्त्य संवादे श्रीललिता त्रिशती स्तोत्रकथनं सम्पूर्णम् अथ ध्यानम् अतिमधुरचापहस्तामपरिमितामोदबाणसौभाग्याम् अरुणामतिशयकरुणामभिनवकुलसुन्दरीं वन्दे हयग्रीव उवाच इत्येवं ते मया ख्यातं देव्या नाम शतत्रयम् रहस्यातिरहस्यद्वाद् गोपनीयं त्वया मुने शिववर्णानि नामानि श्रीदेव्या कथितानि हि शक्त्यक्षराणि नामानि कामेश कथितानि च उभयाक्षरनामानि युभाभ्यां कथितानि वै
तदन्यैर्ग्रथितं स्तोत्रम् एतस्य सदृशं किमु ज्ञानेन सदृशं स्तोत्रं श्रीदेवी प्रीतिदायकम् लोकत्रयेऽपि कल्याणं सम्भवेन्नात्र संशयः। सूत उवाच इति अयमुखगीतं स्तोत्रराजन्निशम्य प्रगलितकलुषो भूच्चित्तपर्याप्तिमेत्य निजगुरुमथनत्वा कुम्भजन्मा तदुक्तं पुनरधिकरहस्यं ज्ञातुमेवं जगाद। अगस्त्य उवाच अश्वानन महाभाग रहस्यमपि मे वद शिववर्णानि कान्यत्र शक्तिवर्णानि कानि हि उभयोरपि वर्णानि कानि वा वद देशिक इति पृष्टः कुम्भजेन हयग्रीवो वदत् पुनः। हयग्रीव उवाच तव गोप्यं किमस्तीह साक्षादम्बानुशासनात् इदं त्वतिरहस्यन्ते वक्ष्यामि शृणु कुम्भज एतद्विज्ञानमात्रेण श्रीविद्या सिद्धिदा भवेत् कत्रयं हृद्वयं चैव शैवो भागः प्रकीर्तितः शक्त्यक्षराणि शेषाणि रीङ्कार उभयात्मकः एवो विभागमज्ञात्वा ये विद्या जपशालिनः न तेषां सिद्धिदा विद्या कल्पकोटिशतैरपि चतुर्भिः शिवचक्रैश्च शक्तिचक्रैश्च पञ्चभिः नवचक्रैश्च संसिद्धं श्रीचक्रं शिवयोर्वपुः त्रिकोणमष्टकोणं च दशकोणद्वयं तथा चतुर्दशारञ्चैतानि शक्तिचक्राणि पञ्च च बिन्दुश्चाष्टदलं पद्मं षोडशपत्रकम् चतुरश्रं च चत्वारि शिवचक्राण्यनुक्रमात् त्रिकोणे मैन्दवं श्लिष्टम् अष्टारेष्टदलाम्बुजम् दशादयोः षोडशारं भूगृहं भुवनाश्रके शैवानामपि शाक्तानां चक्राणां च परस्परम् अविनाभावसम्बन्धं यो जानाति स चक्रवित् त्रिकोणरूपिणी शक्तिर्बिन्दुरूपपरः शिवः अविनाभावसम्बन्धं तस्माद्बिन्दुत्रिकोणयोः एवो विभागमज्ञात्वा श्रीचक्रय्यः समर्चयेत् न तत्फलमवाप्नोति ललिताम्बा न तुष्यति। ये च जानन्ति लोकेऽस्मिन् श्रीविद्याचक्रवेदिनः सामान्यवेदिनः सर्वे विशेषज्ञोऽति दुर्लभः स्वयं विद्याविशेषज्ञः विशेषज्ञं समर्चयेत् तस्मै देयं ततो ग्राह्यम् अशक्तस्तस्य दापयेत् अन्धं तमः प्रविशन्ति ये विद्यां समुपासते इति श्रुतिरपाहैतान विद्योपासकान् पुनः विद्यान्योपासकानेव निन्दत्यारुणिकी श्रुतिः अश्रुतासश्रुतासश्च यज्जानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकता इव संयन्ति रश्मिभिः समुदीरिताः अस्मालोकादमुष्माञ्चेत्याहचारण्यकश्रुतिः यस्य नो पश्चिमं जन्म यदि वा शङ्कर स्वयं तेनैव लभ्यते विद्या श्रीमत्पञ्चदशाक्षरी इति मन्त्रेषु बहुधा विद्याया महिमोच्यते मोक्षैकहेतुविद्या तु श्रीविद्या नात्र संशयः न शिल्पादिज्ञानयुक्ते विद्वच्छब्दः प्रयुज्यते मोक्षै
सर्वैकहेतुविद्या सा श्रीविद्यैव न संशयः तस्माद्विद्याविदेवात्र विद्वान् विद्वानितीर्यते स्वयो विद्याविदेदद्याख्यापयेतद्गुणान् सुधीः स्वयो विद्यारहस्यज्ञः विद्यामाहात्म्यवेद्यपि विद्याविदन्नार्चयेच्चेत् को वा तं पूजयेज्जनः प्रसङ्गादिदमुक्तन्ते प्रकृतं शृणु कुम्भज यः कीर्तयेत् सकृद्भक्त्या दिव्यनामशतत्रयम् तस्य पुण्यमहौ वक्ष्ये शृणु त्वं कुम्भसम्भव रहस्यनाम साहस्रपाठे यत्फलमीरितं तत्फलं कोटिगुणितमेकनाम जपाद्भवेत् कामेश्वरी कामेशाभ्यां कृतन्नाम शतत्रयम् नान्येन तुल्येदेतत् स्तोत्रेणान्यकृतेन च श्रियः परम्परा यस्य भाविवाचोत्तरोत्तरम् तेनैव लभ्यते चैतत् पश्चात् श्रेयः परीक्षयेत् अस्या नाम्नां त्रिशत्यास्तु महिमा केन वर्णयते या स्वयं शिवयोर्वक्त्र पद्माभ्यां परिनिसृता नित्यं षोडश संख्याकान् विप्राणादौ तु भोजयेत् अभ्यक्तां स्थिलतैलेन स्नातानुष्णेन वारिणाम् अभ्यर्च्य गन्धपुष्पाद्यैः कामेश्वर्यादिनामभिः सूपापूपैः शर्कराद्यैः पायसैः फलसंयुतैः विद्याविदो विशेषेण भोजयेत् षोडशद्विजान् एवं नित्यार्चनं कुर्यादादौ ब्राह्मणभोजनम् त्रिशतीनामभिः पश्चात् ब्राह्मणान् क्रमशोर्चयेत् तैलाभ्यङ्गादिकं दत्त्वा विभवे सति भक्तितः शुक्लप्रतिपदारभ्य पौर्णमास्यवधिः क्रमात् दिवसे दिवसे विप्रा भोज्या 20 संख्यया दशभिः पञ्चभिर्वापि स्त्रीभिरेकेन वादिनैः 30-60 विप्राः सम्भोज्यास्त्रिशतं क्रमात् एवं यः कुरुते भक्त्या जन्म मध्ये सकृन्नरः तस्यैव सफलं जन्म मुक्तिस्तस्य करे स्थिरा रहस्य नाम साहस्रभोजनेऽप्यवमेव हि आदौ नित्यबलिं कुर्यात् पश्चात् ब्राह्मणभोजनम् रहस्य नाम साहस्रमहिमायो मयोदितः शशीकरानुरत्रैकनाम्नो महिमवारिधेः वाग्देवी रचिते नाम साहस्रे यद्यदीरितं तत्फलं कोटिगुणितं नाम्नोऽप्येकस्य कीर्तनात् एतदन्यैर्जपैः स्तोत्रैरर्चनैर्यत्फलं भवेत् तत्फलं कोटिगुणितं भवेन्नाम शतत्रयात् वाग्देवी रचिते स्तोत्रे तादृशो महिमा यदि साक्षात् कामेशी कृतेऽस्मिन् गृह्यतामिति सकृत् संकीर्तनादेव नाम्नास्मिन् शतत्रये भवेत् चित्तस्य पर्याप्तिर्न्यूनमन्यानपेक्षिणी न ज्ञातव्यमितोऽप्यन्यन्न जप्तव्यं च कुम्भज यद्यत् साध्यतमं कार्यं तत्तदर्थमिदं जपेत् तत्तत्फलमवाप्नोति पश्चात् कार्यं परीक्षयेत् ये प्रयोगास्तन्त्रेषु तैस्तैर्यत् साध्यते फलम्
तत्सर्वं सिद्ध्यति क्षिप्रं नाम त्रिशतकीर्तनात् आयुष्करं पुष्टिकरं पुत्रदौ वश्यकारकं विद्याप्रदं कीर्तिकरं सुखवित्वप्रदायकं सर्वसम्पत्प्रदं सर्वभोगदं सर्वसौख्यदं सर्वाभीष्टप्रदं चैव देव्या नाम शतत्रयम् एतज्जपपरो भूयानान्यदिच्छेत् कदाचन एतत् कीर्तनसन्तुष्टा श्रीदेवी ललिताम्बिका भक्तस्य यद्यदिष्टं स्यात् तत्तत् पूरयते ध्रुवम् तस्मात् कुम्भोद्भवमुने कीर्तयत्वमिदं सदा नापरं किञ्चिदपि ते बोद्धव्यमवशिष्यते इति ते कथितं स्तोत्र ललिता प्रीतिदायकम् ना विद्या वेदिने ब्रूया ना भक्ताय कदाचन न शठाय न दुष्टाय ना विश्वासाय कर्हिचित् यो ब्रूयात् त्रिशतीं नाम्नां तस्यानर्थो महान् भवेत् इत्याज्ञा शाङ्करी प्रोक्ता तस्मात् गोप्यमिदं त्वया ललिता प्रेरितेनैव मयोक्तं स्तोत्रमुत्तमम् रहस्य नाम साहस्रादपि गोप्यमिदं मुने सूत उवाच एवमुक्त्वा हयग्रीवः कुम्भजन्तापसोत्तमम् स्तोत्रेणानेन ललितां स्तुत्वा त्रिपुरसुन्दरीम् आनन्दलहरीमग्नमानसः समवर्तत इति श्री ब्रह्माण्डपुराणे उत्तराखण्डे श्री हयग्रीवागस्त्य संवादे श्री ललिता त्रिशती स्तोत्रकथनं सम्पूर्णम्। ओम श्री गुरुभ्यो नमः। अथ ध्यानम् अतिमधुर चापहस्तामपरिमितामोदबाण सौभाग्याम् अरुणामतिशय करुणामभिनव कुलसुन्दरी वन्दे। अथ उत्तरपीठिका। हयग्रीव उवाच इत्येवं ते मया ख्यातं देव्यानामशतत्रयं रहस्यातिरहस्यत्वाद् गोपनीयं त्वया मुने शिववर्णानि नामानि श्रीदेव्या कथितानि हि शक्त्यक्षराणि नामानि कामेश कथितानि च उभयाक्षरनामानि ह्युभाभ्यां कथितानि वै तदन्यैर्ग्रथितं स्तोत्रम् एतस्य सदृशं किमु ज्ञानेन सदृशं स्तोत्रं श्रीदेवी प्रीतिदायकं लोकत्रयेऽपि कल्याणं सम्भवे नात्र संशयः। सूत उवाच इति हयमुखगीतं स्तोत्रराजं निशम्य प्रगलितकलुषो भूचित्तपर्याप्तिमेत्य निजगुरुमथनत्वा कुम्भजन्मा तदुक्तं पुनरधिकरहस्यं ज्ञातुमेवं जगाद। अगस्त्य उवाच अस्वानन महाभाग रहस्यमपि मे वद शिववर्णानि कन्यत्र शक्तिवर्णानि कानि हि उभयोरपि वर्णानि कानि वा वद देशिक इति पृष्ठ कुम्भजेन हयग्रीवो वदत् पुनः। हयग्रीव उवाच तव गोप्यं किमस्तीह साक्षादम्बानुशासनात् इदं त्वतिरहस्यन्ते वक्ष्यामि शृणु कुम्भज एतद् विज्ञानमात्रेण श्रीविद्या सिद्धिदा भवेत् कत्रयं हद्वयं चैव शैवो भागः प्रकीर्तितः
शक्त्यक्षराणि शेषाणि ह्रीङ्कार उभयात्मकः एवौ विभागमज्ञात्वा ये विद्या जपशैलशालिनः न तेषां सिद्धिदा विद्या कल्पकोटिशतैरपि चतुर्भिः शिवचक्रैश्च शक्तिचक्रैश्च पञ्चभिः नवचक्रैश्च संसिद्धं श्रीचक्रं शिवयोर्वपुः त्रिकोणमष्टकोणं च दशकोणद्वयं तथा चतुर्दशारं गीतानि शक्तिचक्राणि पञ्च च बिन्दुश्चाष्टदलं पद्मं षोडशपत्रकं चतुरस्रं च चत्वारि शिवचक्राण्यनुक्रमात् त्रिकोणे बैन्दवं श्लिष्टम् अष्टारेष्टदलाम्बुजं दशारयोः षोडशारं भूगृहं भुवनाश्रके शैवानामपि शाक्तानां चक्राणां च परस्परम् अविनाभावसम्बन्धं यो जानाति स चक्रवित् त्रिकोणरूपिणी शक्तिर्बिन्दुरूपपरशिवः अविनाभावसम्बन्धं तस्माद्बिन्दुत्रिकोणयोः एवौ विभागमज्ञात्वा श्रीचक्रै यत्समर्चयेत् न तत्फलमवाप्नोति ललिताम्बा न तुष्यति ये च जानन्ति लोकेऽस्मिन् श्रीविद्याचक्रवेदिनः सामान्यवेदिनः सर्वे विशेषज्ञोऽति दुर्लभः स्वयं विद्याविशेषज्ञः विशेषज्ञं समर्चयेत् तस्मै देयं ततो ग्राह्यम् अशक्तस्तस्य दापयेत् अन्धं तमः प्रविशन्ति यो विद्यां समुपासते इति श्रुतिरपाहैतान् विद्योपपासकान् पुनः विद्यान्योपासकानेव निन्दत्यारुणिकी श्रुतिः अश्रुता शुश्रुताश्च यच्छानो यज्वनः स्वर्यन्तो नापयीक्षन्त इन्ते इन्द्रमग्निश्च ये विदुः सिकता इव संयन्ति रश्मिभिः समुदीरिता अस्माल्लोकादमुष्माच्चेत्याह चारण्यकश्रुतिः यस्य नो पश्चिमं जन्म यदि वा शङ्करः स्वयं तेनैव लभ्यते विद्या श्रीमत्पञ्चदशाक्षरी इति मन्त्रेषु बहुधा विद्याया महिमोच्यते मोक्षैकहेतुविधातु विद्यातु श्रीविद्या नात्र संशयः न शिल्पादि ज्ञानयुक्ते विद्वच्छब्दः प्रयुज्यते मोक्षैकहेतुविद्या सा श्रीविद्यैव न संशयः तस्माद्विद्या विदेवात्र विद्वान् विद्वानितीर्यते स्वयो विद्या विदे दद्यात् ख्यापये तद्गुणान् सुधीः स्वयं विद्या रहस्यज्ञः विद्या माहात्म्यवेद्यपि विद्याविदन् नार्चयेच्चेत् को वा तं पूजयेज्जनः प्रसंगादि मुक्तन्ते प्रकृतं शृणु कुम्भज यः कीर्तयेत् सकृद्भक्त्या दिव्यनामशतत्रयं तस्य पुण्यमहं वक्ष्ये शृणुत्वं कुम्भसम्भव रहस्य नाम साहस्र पाठे यत् फलमीरितं तत्
फलं कोटिगुणितम् एकनाम जपत् भवेत्। कामेश्वरी कामेशाभ्यां कृतं नाम शतत्रयम् नान्येन तुलयेत तत् स्तोत्रेणान्यकृतेन च श्रियः परम्परायस्य भाविवाचोत्तरोत्तरम् तेनैव लभ्यते चैतत् पश्चाच्छ्रेय परीक्षयेत् अस्यानाम्नां त्रिशत्यास्तु महिमा केन वर्ण्यते या स्वयं शिवयोर्वक्त्र पद्माभ्यां परिनिसृता नित्यं षोडश संख्याकान् विप्रानादौ तु भोजयेत् अभ्यक्तां स्थिलतैलेन स्नातानुष्णेन वारिणा अभ्यर्च गन्धपुष्पाद्यैः कामेश्वर्यादिनामभिः सूपापूपैः शर्कराद्यैः पायसैः फलसंयुतैः विद्याविदो विशेषेण भोजये षोडशद्विजान् एवं नित्यार्चनं कुर्यादादौ ब्राह्मणभोजनं त्रिशतीनामभिः पश्चात् ब्राह्मणान् क्रमशोर्चयेत् तैलाभ्याङ्गादिकं दत्वान् विभवे सति भक्तितः शुक्लप्रतिपदारभ्य पौर्णमास्यवधिक्रमात् दिवसे दिवसे विप्रा भोज्या 20 संख्यया दशमिः पञ्चभिर्वापि त्रिभिरेकेन वादिनैः 63 विप्राः सम्भोज्यास्त्रिशतं क्रमात् एवय्यः कुरुते भक्त्या जन्म मध्ये सुकृन्नरः तस्यैव सफलं जन्म मुक्तिस्तस्य करे स्थिरा रहस्य नाम साहस्र भोजनप्येवमेव हि आदौ नित्यबलिं कुर्यात् पश्चात् ब्राह्मण भोजनं रहस्य नाम साहस्र महिमायो मयोदितः शीकराणुपुत्रैक नाम्नो महिमवारिधेः वाग्देवी रचिते नाम साहस्ने यद्यदीरितं तत्फलं कोटिगुणितं नाम्नोऽप्येकस्य कीर्तनात् एतदन्यैर्जपैस्तोत्रैर्अर्चनैर्यत्फलं भवेत् तत्फलं कोटिगुणितं भवेन्नाम शतत्रयात् वाग्देवी रचिते स्तोत्रे तादृशो महिमा यदि साक्षात् कामेश कामेशि कृतोऽस्मिन् गृह्यतामिति सकृत् संकीर्तनादेव नाम्नान्नस्मिन् शतत्रये भवेत् चित्तस्य पर्याप्तर्न्यूनमान्यापेक्षिणी न ज्ञातव्यमिति मितोऽप्यन्यान् न चप्तव्यं च कुम्भज यद्यत् साध्यतमं कार्यं तत्तदर्थमिदं जपेत् तत्तत् फलमवाप्नोति पश्चात् कार्यं परीक्षयेत् ये प्रयोगास्तन्त्रेषु तैस्तैर्यत् साध्यते फलम् तत्सर्वं सिद्ध्यति क्षिप्रं नाम 300 कीर्तनात् आयुष्करं पुष्टिकरं पुत्रदौवस्यकारकं विद्याप्रदं कीर्तिकरं सुखवित्वप्रदायकं सर्वसम्पत्प्रदं सर्वभोगदं सर्वसौख्यदं सर्वाभीष्टप्रदं चैव देव्या नाम शतत्रयम् एतज्जपपरो भूयान् नान्यदिच्छेत् कदाचन एतत्
कीर्तिन सन्तुष्टा श्रीदेवी ललिताम्बिका भक्तस्य यद्यदिष्टं स्यात् तत्तत् पूरयते ध्रुवम् तस्मात् कुम्भोद्भव मुने कीर्तय त्वमिदं सदा नापरं किञ्चिदपि ते बोद्धव्यमवशिष्यते इति ते कश्चितं स्तोत्रं ललिता प्रीतिदायकम् नाविद्या वेदिने ब्रूयान् न भक्ताय कदाचन न शठाय न दुष्टाय न विश्वासाय कर्हिचित् यो ब्रूयात् त्रिशतीं नाम्नां तस्यानर्थो महान् भवेत् इत्याज्ञा शाङ्करी प्रोक्ता तस्माद्रोप्यमिदं त्वया ललिता प्रेरितेनैव मयोक्तं स्तोत्रमुत्तमम् रहस्य नाम साहस्रादपि गोप्यमिदं मुने सूत उवाच एवमुक्त्वा हयग्रीवः कुम्भजन्तापसोत्तमम् स्तोत्रेणानेन ललितां स्तुत्वा त्रिपुरसुन्दरीम् आनन्दलहरीमग्न मानस समवर्तत इति श्रीब्रह्माण्डपुराणे उत्तराखण्डे श्रीहयग्रीवागस्त्य संवादे श्रीललिता त्रिशती स्तोत्र कथनं सम्पूर्णम्।